सन्तानप्राप्तिकी ऋणविमुक्तिकि ज्ञानसिद्धिकि ॐ श्री सुब्रह्मण्येश्वर अष्टोत्तरशतनामावली सुब्रह्मण्यं सुब्रह्मण्यं षण्मुखनाद सुब्रह्मण्यं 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 शङ्करपुत्र सुब्रह्मण्यम् ॐ श्रीसुब्रह्मण्याष्टोत्तरशतनामावली ॐ स्कन्दाय नमः ॐ गुहाय नमः ॐ षण्मुखाय नमः ॐ फालनेत्रसुताय नमः ॐ प्रभवे नमः ॐ पिङ्गलाय नमः ॐ कृत्तिकासोनवे नमः ॐ सिखिवाहाय नमः ॐ द्विषड्भुजाय नमः वो द्विषन्नेत्राय नमः ॐ शक्तिधराय नमः ओं पिसितासप्रभञ्जनाय नमः वों तारकासुरसंहारिणे नमः वों रक्षोबलविमर्दनाय नमः ॐ मत्ताय नमः ॐ प्रमत्ताय नमः ॐ उन्मत्ताय नमः वो सुरसैन्यसुरक्षकाय नमः ॐ देवसेनापतये नमः ॐ प्राज्ञाय नमः ॐ कृपालवे नमः ॐ भक्तवत्सलाय नमः ॐ गुमासुताय नमः ॐ शक्तिधराय नमः ॐ कुमाराय नमः ॐ क्रौञ्चदारणाय नमः ॐ सेनान्यै नमः ॐ अग्निजन्मने नमः ॐ विशाखाय नमः ॐ शङ्करात्मजाय नमः ॐ शिवस्वामिने नमः ॐ गुणस्वामिने नमः ॐ सर्वस्वामिने नमः ॐ सनातनाय नमः ॐ अनन्तशक्तये नमः वो क्षोभ्याय नमः ॐ पार्वतीप्रियनन्दनाय नमः ॐ गङ्गासुताय नमः ॐ शरोद्भूताय नमः ॐ आहूताय नमः ॐ पावकात्मजाय नमः ॐ जृम्बाय नमः ॐ प्रजृम्बाय नमः ॐ विजृम्बाय नमः ं कमलासनसंस्तुताय नमः वो एकवर्णाय नमः वो द्विवर्णाय नमः वों त्रिवर्णाय नमः वों सुमनोहराय नमः वो चतुर्वर्णाय नमः वो पञ्चवर्णाय नमः वो प्रजापतये नमः वो अहर्पतये नमः ॐ अग्निगर्भाय नमः ॐ शमीगर्भाय नमः ॐ विश्वरेतसे नमः ॐ सुरारिघ्ने नमः ॐ हरिद्वर्णाय नमः ॐ शुभकराय नमः ॐ वटवे नमः ॐ वटुवेषभृते नमः ॐ पूष्णे नमः वों गभस्तये नमः वों गहनाय नमः ओं चन्द्रवर्णाय नमः वो कलाधराय नमः वों मायाधराय नमः वं महामायिने नमः वों कैवल्याय नमः ओं शङ्करात्मजाय नमः ओं विश्वयोनये नमः ॐ त्मने नमः ॐ तेजोनिदये नमः ॐ अनामयाय नमः ॐ परमेष्ठिने नमः ॐ परब्रह्मणे नमः ॐ वेदगर्भाय नमः ॐ विराट्सुताय नमः ॐ पुलिन्दकन्याभत्रे नमः ॐ महासारस्वतावृताय नमः वो आश्रिताखिलदात्रे नमः ॐ चोरग्नाय नमः ॐ रोगनाशनाय नमः ॐ अनन्तमूर्तये नमः ॐ आनन्दाय नमः ॐ शिखण्डीकृतकेतनाय नमः ॐ डम्बाय नमः ॐ परमडम्बाय नमः ॐ महाडम्बाय नमः ॐ वृषाकपये नमः ओं कारणोपात्तदेहाय नमः ॐ कारणातीतविग्रहाय नमः ॐ अनीश्वराय नमः ॐ अमृताय नमः ॐ प्राणाय नमः ं प्राणायामपरायणाय नमः ॐ विरुद्धहन्त्रे नमः ॐ विरग्नाय नमः ॐ रक्तश्यामगलाय नमः ॐ सुब्रह्मण्याय नमः ॐ गुहाय नमः ॐ प्रीताय नमः ॐ ब्रह्मण्याय नमः ॐ ब्राह्मणप्रियाय नमः ॐ वंशवृद्धिकराय नमः ॐ वेदाय नमः ॐ वेद्याय नमः ॐ अक्षयफलप्रदाय नमः